का नाम विद्या? मानवस्य कल्याणार्थं विद्या आवश्यकी इत्यत्र सन्देहः नास्ति। बाल्यात् आरभ्य मानवः विविधशास्त्राणाम् अध्ययनं करोति। ततः प्राप्तशिक्षणः सः धनसम्पादनं वा स्वस्य जीवनोपायं वा संसाधयति। किन्तु एतादृशी विद्या तस्य आत्मोद्धारणमार्गं प्रकाशयति वा इति संशयार्हः विषयः। एषः जनः शिक्षितः अपि बहुशः अविद्यावान् स्यात्। तथैव कश्चित् अशिक्षितः अपि कदाचित् विद्यावान् भवेत्। सर्वासु आधुनिकासु शालासु पाठ्यक्रमः छात्रेभ्यः शिक्षणं ददाति, न तु विद्याम्। अस्य प्रशिक्षणविद्यालयस्य गुणलक्षणानि कानि? आद्यगुणः तु छात्रेषु प्रतियोगिताभावस्य स्पर्धाभावस्य च बाल्यावस्थायाम् एव अभ्यासः। ततः परिणामरूपेण कोऽपि छात्रः स्वसामर्थ्यं ज्ञातुं प्रयत्नं न कुर्यात्। उदाहरणार्थं मत्स्यः जलतरणे स्वाभाविकतया निपुणः, किन्तु जलात् निष्कासितस्य मत्स्यस्य वृक्षारोहणशिक्षणे वर्षशतात्मकः अपि प्रयत्नः व्यर्थः एव। यद्यपि सर्वे सैनिकाः समानयुद्धविद्यां प्राप्तवन्तः, यः सैनिकः धर्मरतः सः एव रणे महावीर्यतां प्रदर्शयेत्। तथा एव सांसारिकजीवनसङ्ग्रामे नूनं विशिष्टशिक्षणं न सफलतासूचकम्। विद्याग्रहणसामर्थ्यं जनेषु भिन्नं भवति। तत्सामर्थ्यं तेषां मनस्थितिं पूर्वसंस्काराञ्च अनुसृत्य भवति। अन्यत् निदर्शनं महाभारतात् व्युत्पादितं। कुरुवंशे धृतराष्ट्रः, पाण्डुः, विदुरः च पितामहेन भीष्मेण समानशिक्षाभ्यासं प्रापितवन्तः। तथापि अन्ते धृतराष्ट्रः महाभारतयुद्धे धर्मपक्षः कः इति न ज्ञातवान्, किन्तु विदुरः श्रीकृष्णानुग्रहं प्राप्तवान्। विद्या तु एतस्मात् भिन्ना। विद्या ददाति विनयं, विनयात् याति पात्रतां, पात्रत्वात् धनमाप्नोति, धनात् धर्मं, ततः सुखम्। इदं सुभाषितं विद्यायाः लक्षणं दर्शयति। विद्या जने विनयं जनयति। विनयात् सः जनः पात्रतां प्राप्तः अग्रे धनम् आप्नोति। विद्यायुक्ता बुद्धिः तं धर्मकार्ये धनस्य विनियोगाय प्रेरयति। धर्मेण सः सुखम् अनुभवति। विद्या सदसज्ञानस्य शाश्वताशाश्वतज्ञानस्य च मूलभूतस्य विवेकस्य प्रदात्री। अध्यात्मविद्या विद्यानाम् इति गीतायां भगवद्वचनं भगवत्स्वरूपं सद्विद्या इति वर्णयति। विद्यासम्पन्नः दूरदर्शी जनः आत्यन्तिकश्रेयस्कराणि कर्माणि एव आचरति, न तु सकामप्रेयस्कराणि कर्माणि। अतः एतादृशीं सद्गुणवर्धिनीम् आत्मोद्धारिणीं विद्यां प्राप्तुम् अस्माभिः सदा यत्नः करणीयः।